पवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सवाह्याभ्यन्तरशुचि हरस्मृतः सर्वविपत्तितारिणि सर्वसमृद्धिकारिणी अस्माकं सर्वेषां भगवद्भक्तानां करोनादिवैरान् कृत सर्वत्वरपरिहारद्वारा मरणारि भयनिवृत्त्यर्थं क्षेमस्थैर्यविदयाभय आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं श्रीपेदावरमठाधीशानां श्रीविश्वेशतीर्थश्रीपादानां प्रेरणया कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थस्य श्रीभारतीरमणमुख्यप्राणान्तर्गत श्रीमहाविष्णानुग्रहसिद्ध्यर्थं यथाशक्ति यथा मती भगवद्भक्तैः साकं श्रीविश्वेशतीर्थश्रीपादैः स्वप्नसूचिता श्रीविष्णुसहस्रनामस्तोत्रपारायणं नाम त्रयमन्त्रतपं च वयं सर्वे कुर्मः अनुज्ञां देहि ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य भगवान वेद या सरुषि अनुष्टुप छंदः श्री विश्वरूपे श्री महाविष्णुर देवता श्री महाविष्णु प्रसाद सिद्धरते परायणी विनियोगः ओम नमो भगवते वासुदेवाय कृष्णाय नमः ओम ओम विष्णु कृष्ण सर्वशक्तारो भूतभव्यभवप्रभुः भूतकृद्भूतकृद्भावो ग्रत, भूतात्मा भूता भूतभावनः भूतात्मा परमात्मात्रमुक्तानां परमं गतिः अव्ययः पुरुषः साक्षे शे तन्मोखर एव च योगो योगविधानेता प्रधानपुरुषेश्वरः नारसिंहवपुश्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थानर्भूतमिभव प्रभुरीश्वरः स्वयम्भूशम्भुरादित्यः पुष्कराक्षोमः स्वनः अनातिनिदनो धाता विधाता दतत्तमः अप्रमेयो हृषी केशः पद्मना प्रभुः विश्वकर्मा मनुस्त्वष्टस्तविष्टश्च विरोध्रुवः अग्राह्य शाश्वतः कृष्णो रोहिताक्षः प्रदरधनुः प्रभूतस्तिककोब्धामा पवित्रं परम् ईशान प्राणदप्राणो प्राणो श्रेष्ठः प्रजापतिः हिरण्यकर भो भूकरभो माधवो मधुसूदनः ईश्वरो विक्रमीधन्वीमेधवी विक्रमक्रमः

वसुरवसुमनः सत्यः समात्मा संहितः समः ममोह कुण्डरी काक्षोशकमावृषकृतिः रुद्रो बहुशिरा भद्रर्विश्वयो निःश्रुतिश्रवाः अमृतः शाश्वतस्थाणुर्वरारो महान्तपाः सर्वुर्विश्वक्सेनोदनार्दनः वेदो वेदविदो रङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षसुराध्यक्षो धरे माध्यक्षः कृता कृतः चतुरात्मा चतुरहच्चतुरदंश्चतुर्भुजः भ्राविष्णुरभोदनं भोक्ता रविष्णुरथगरारिजः अनभो विजयो देता विश्वयो निःपुनवसुः उपेन्द्रो वामनः प्रांशुरामोघु चिरोर्जितः अतीन्द्रः संग्रहः सर्वोद्धृतात्मा नियमो यमः वेद्यो वैद्यः सदा मधुः अतीन्द्रियो मम बलः महाबुद्धरमं वीर्यो मम शक्त द्युतिः अनिर्वदेश्य वश श्रीबाणमी आत्मा महंतिर्दकर महेश्वरो मही भरतारीनिवादसतांगति हे अनिरुध्धसरांधो गुरिंदोगो विदांपति हे मरीचरदामनो प्रजापति अमृत सरव धृष्ट सिंहस्तंधाता गुंधिनं स्थिरः अजो धाम सत्यसत्य पराक्रमह निमिशो निमिषास्त्र एव ततपति अग्रणी ग्रामणी श्रीमान्याय नेत अजमीरणा सहस्रमूर्ध विश्वात्मा सहस्राक्ष सहस्रपात आवर्तनो निवृत्तात्मा संवृतस्तंत्रमरघण अहस्तं वर्तको वहनिरनिरोधरणीधर सुप्रसाद प्रसन्नात्मा विश्वधुग् विश्वभुग् विभु सत्कर्ता सत्कृतः सादरो नरनारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छितिः सिद्धात्सिद्धसं कल्पः सिद्धिरःसिद्धिसाधनम् वृषा हि वृषभो विष्णुर्विषभयवा वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुबुदो दुर्धरो वाग्मी महेन्द्रो वसुरो वसुः नैकरूपो बृहद्रूपशिपिविष्टः प्रकाशनः ऊदस्तेजोधरः प्रकाशात्मा प्रतापनः ऋद्धाक्षरो मन्त्रचन्द्रांशरभातिः अमृतांशुभो शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यफलमपराक्रमः भूतभौ भवन्नन्तः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामकृदः प्रभुः युगादिकृद्युगावरतो नीतमायो महं शनः अदृशो व्यक्तरूपश्च इष्टो विशिष्टशिष्टेष्ठशिखण्डीनां वृषः क्रोधः क्रोधकृत्कर्ता विश्ववाहुरमहीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः धृयो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोक स्थरण स्थर शूर शोर गणेशर अनुकूल शर्त पद्मी पद्मेक्षण पद्मनाभोरविंदाक्ष पद्म गर्भ शरीर भृत महद्विरुद्धो वृद्धात्मा महाक्षो गरुणध्वज अतुलशरभो भीम समय नो सर्वलक्षणलक्षण्यो लक्ष्मी वाञ्छमिरिञ्जयः विक्षरो रोहितो मार्गोहेतुर्दाोदस्थः महीधरो महाभारवानमिताशनः उद्भवक्षोभणो देव श्रीगर्वः परमेश्वरः करणं कारणं करता विकरता गहनो गह व्यवसायो व्यवस्थानसंस्थानस्थान रोधुवः पररजः परमस्पष्टस्पष्ट सुभेक्षणः रामो विरामो विरजो महोनीयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणधः प्रणवः पृथुः किरण्यकरभत्रुघ्नो व्याप्तो वायुरथोऽक्षतः रतुस्तुदर्शनः कालः परमेष्ठीपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुप्रमाणं वीदं ययम् अरथो न रथो महा महाधनः अनरविन्नस्तवेष्टोहु धर्मयोपो महमुखः नक्षत्रनेमिर नक्षत्री क्षमक्षामसमीहनः यज्ञैज्यो महेजश्च कृतसत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृतः सुमुखः सूक्ष्मः सुघोषः मनोहरोदितक्रोधो स्वापनस्ववशो स्वापनस्वशो व्यापीनैकात्मनेककर्मकृत वत्सरो वत्सरो वत्सी रत्नकरबोधनीश्वरः धर्मकृद्धर्मकृद्धर्मी सहसक्षरमक्षरम् अभिज्ञाता सहस्रां कृतलक्षणः भवस्ति नेमिः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतरगोक्ता ग्रहणगम्यः पुरातनः शरीरीभूतभृद्भोक्ता कपीन्द्रो दक्षिणः सोमपोमृतपः सोमः पुरुजः विनयोजयः सत्यसन्धो दार्हस्तात्त्वतां पतिः दीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्भो महोदय शयोऽन्तकः अजो महाधस्वाभायोमित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधरमातृविक्रमः महर्षः कपिलाचार्यः कृतज्ञोमेधिनीपतिः त्रिपदस्तु दशाध्यक्षो महाशृङ्गः कृतान्तकृत महाबराहो गोविन्दश्रुषेणः कनकाङ्गदीः गुह्यो गभीरोगनो गुप्तश्चक्रगदाधरः वेदा स्वाङ्गोदितः कृष्णो दृढस्सङ्करषणोच्युतः वरुणो वरुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगवन् देवनलायुधः आदित्यो ज्योतिरादित्य सहिष्णुरगतिसप्तमः स्वसन्वाह् खण्डपरशुरकारिणो द्रविणः प्रदः दिवः प्रक्सर्वतृग्यासो बचस्पतिरयोनिदः त्रिसाम सामकृत्साम निर्वाणम्भेष्यासकृत्समश्शान्तो निष्ठा शान्तः परायणम् शुभाङ्गः शान्तितस्रष्टा पुदः पुवरेशयः गोहितो गोपत्रगोप्ता वृषभाक्षो वृषप्रियः निवृत्तात्मा संक्षेप्ता क्षेमकृत्सिवः श्रीवत्स वत्सः श्रीवात्स श्रीपति श्रीमताम्बरः श्रीधर श्री श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकरश्रेयश्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दरदोतरगणेश्वरः विदितात्माविधेयात्मा सत्कीर्तिच्छिन्नसंशयः उदीर्ण सर्वतश्चक्षुरनीशतस्थिरः भूषयो भूषणो भूतरविशोकशोकनाशनः अर्चिस्मा अर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धोः प्रतिरतः प्रत्युम्नोमितविक्रमः कालनीमिनिः वीरशौरिशूरिदनीश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः क्वामी कातकृतागमः अनिरदेशविष्णरवीरोऽनन्तो धनन्दयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्म ब्रह्म ब्रह्मविवर्तनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मण्यो ब्राह्मणप्रियः महाकर्मो महाकरतेजा महोरगः महाकृतरम यज्वा महायज्ञो महभिः स्तवप्रियास्तोत्रं चतुस्तोदारणप्रियः पूर्णः पूरयितः पुण्यपुण्यकीर्तिरनामयः मनोज वीर्थको वसुरेता वसु वसुप्रदो वसु प्रदो वाजुदेव वसुर सत्ता सदति सत्कृत सत्ता सत्ति सत्ण शूरथे नो यद्रेष्ठ संवास सूर्यामुन भूता वाचो वासुदेव दर्पदो नर जलपह जलपदृपराजि विश्वमूर्तरमहामूर्तरीर्थमूर्तिरमूर्तिमान् अनेकमूर्तिरो व्यक्तः शतमूर्तिश्शताननः श्यत्ता एकोऽनेकस्स वः कः किं यत्तत्पदमनुत्तमं लोकबन्धुरलोकनाथो मधवोभक्तवत्सलः सुवर्णवर्णो हिमङ्गोवराङ्गश्चन्दनाङ्गी दिरा हविशमस्सुन्यों व्रतार्थिरा चलस चलहं अमानी मानदो मान्यों लोकस्वामी त्रिलोकधृक सुमेधा मेधा जोधिन्य सत्यमेधा धरा धरा हं तेजो विशोधितधरा सर्वशत्राग्रतां बरा हं प्रग्रहो निग्रहो यग्रो निकस्त्रंगो गदाग्रकहं चत्रमूर्तस्तत्रा बहस चत्राव्योहस चत्रागतिही चतुरात्मा चतुरभावश्चतुर्वेदविवेकपात् समावर्तोत्मा दृजयो दुर दुरविक्रमः दुर्लभो दृगमो दुर दृगो दुर दुर दुरा दुरावासो दुरायः शुभाङ्गो लोकसारङ्गस्तुतन्तुस्तन्तुवरधनः इन्द्रकरमामहं कर्मं कृतकर्मा कृतारमहम् उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वा तनु शृङ्गेरयन्तः सर्वविद्यैः सुवर्णबिन्दुरक्षोभ्यः सर्ववामीश्वरेश्वरः महाह्रदो महादरतो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः परजन्यः पावनो निलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभ सुरतसिद्धशुरश्व नग्रो दुमस्ाणोराषूद नहस्रा सप्तरा सत्तवाहनूर्तिरन गोचिभयनाशन अनबृहत्शस्तूरो अधृतस्वृत स्वास्थ्यंशो वंशवरधन भारभृत्थि योगी योगी सर बताम आश्रम श्रमण क्षा सुबह वायुवान बार युगाहना हम धनत धरो धनत वेदो रंडो दम हिता गमा हम अबरा अधितात सरे वसहो नियंता नियमों यमा हम सत्ता सत्य सत्य धरे अभिप्राय या प्रियार हो ना प्रियकृत पिए दीवारेधना हम यह सूर्य चरोता भक्ति अनंतो होता फुक भोकता सुखदोनी कदोग्रजा हा अन्यथा बिंदना सदा मर्शी लोका दिशा नमः भुता सना सना तना तना कपिरा कपिरो यहा स्वस्तिर स्वस्तिकर स्वस्ति स्वस्तिफुक स्वस्तिदक्षिणा स्वस्ति हा अरवो त्रकुण्डली चक्री विक्रम्योर्त शासना हा शब्दा दिखर शब्दा अक्रूरः पेशलो रक्षो दक्षिणक्षमिणां वरः वीतः यः पुण्यश्रवणकीर्तनः उत्तो दुष्कृतिः पुण्यो दुः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीतितमन्युरभयापहः चतुरश्रोगभीरात्मा विदिशो व्यादिशो दिशः अनादरभूर्भुवो लक्ष्मीसुवीरोचिराङ्गलः जननो जन जनमाकर भीमो भीम पराक्रमह आधारणिलयो धाता पुष्प प्रदगरह पूर्वक सत्वता धार प्राण तपणवपणह प्रवानम प्राण निलय प्राण हृत्प्राण जीवनह तत्त्वं तत्व विरेखात्म चन्नवृत्ति चरादिकह यज्ञो यज्ञपतर यज्वा यज्ञंगो यज्ञवाहनह यज्ञभृत्यज्ञकृत्यग्नियज्ञभुक्त्यज्ञसाधनः यज्ञान्तकृत्यज्ञ आत्मयो निःस्वयं दातो वैखानः सामगायनः देवकीरन्न स्रष्टाश्रतीशः पापनाशनः शङ्कन्दके चक्रीशाङ्गधन्वागत धरः रथाङ्गपाणिरक्षोभः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति वनमाले गधीशाङ्गी शृङ्गे चक्रे चनन्दकी श्रीमान्नारायणो विष्णुरवासुदेवोऽभिरक्षतु वनमाले गदीशाङ्गी शृङ्गे चक्रे च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमैति श्रीराम राम रामेति रमे रामे मनोरमी सहस्रनाम तत्तुल्यं रामनाम रामने श्रीराम नाम वह नमती अच्युतानंद गोविंद नामोच्चारण भेषदा नश्यति सकारोगा सत्यम सत्यम वादम्यहम अच्युताय नम अनताय नम गोविंदय नम अच्युताय नम आनंदय नम गोविंदय नम अच्युताय नम अन्ताय नम गोविंदय नम अचुताय नमताय नम गोविंदय

അച്ുതായ നമ നന്യ ഗോവിന്ദയ അച്ുത നമവിന്യ അച്ുതായ നമു നമ ഗോവിന്ദയ അച്ഛതയന്മഹ ഗോവിന്ദയ അച്ഛതയന്മ ഗോവിന്ദയ अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः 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 अच्युताय नमः नन्दाय नमः गोविन्दाय नमः अच्युताय नमः नन्ताय नमः गोविन्दाय नमः अच्युताय नमः नन्दाय नमः गोविन्दाय नमः अच्युताय नमः नन्दाय नमः गोविन्दाय नमः अच्युताय नमः नन्ताय नमः गोविन्दाय नमः अच्युताय नमः नमन्ताय नमः गोविन्दाय नमः अच्युताय नमः नन्ताय नमः गोविन्दाय नमः गोविन्दनामोच्चारणभेषजा नश्यन्ति सकलारोगात् सत्यं सत्यं वराम्यहं श्रीरामदय रामदय जय राम राम श्रीरामदय रामदय जय राम राम श्री राम जय राम जय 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 जय राम राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय राम राम श्रीराम जय राम जय जय राम राम श्रीराम जय राम जय जय राम राम श्रीराम जय राम जय जय राम राम दुर्वारदेवारिनिकायकालं संसारसिन्धोरभरञ्चकूलं कृष्णाप्रदत्ताक्षयसन्धुकूलं भवार्णवत्स्योत्तरणानुकूलं तमालनीलं धृत हेममालं विश्वस्य मूलं विविधोरुलीलं भैष्मीविलोलं भुवने भक्तालवालं प्रणमामि बालम् उलूखल राम वरेण बध् कर्शन भवान्ूपाचेत विभद्रपाचेतरे विद्यामे क्षीरोधे पृथुमत न सात सुध हर नैवा गृृण चु रुमति सुसुगवा पय पायाचिर नवनीत मतदे नोतृप्ति बत भगवत पश्यत कृपा नमा कृष्ण प्रवृक्तृष्ण स्मरालम मनसुदा तो भलामी देंम दुलिता तो भलांग दयाम दयीतम निगाम पंचमी स्वीयपरयाय कृष्ण सहोत्सव बद्य बद्यपंचकम तपस्वाध्याय शुश्रूषा कृष्ण पूजा ऋतम मुनि विश्व मिष्ट वंदे परवराटचक्रवर्ति श्रीकृष्णापणमस्तू